शन्न इन्द्राग्नि भवदामवोऽपि शन्न इन्द्रावरुणाराधहव्य शमिन्द्रा सोमा सुविदाय शम्यो शन्न इन्द्रा पूषणा वाजसाधो शन्नो भगा शमुना शंसो अस्तु शन्न पुरन्ति शमुसन्दुराय शन्नः सत्यस्य स्वयमस्य शंसः शन्नो अर्यमा पुरुजादो अस्तु शन्नो दादा शमुदर्तानो अस्तु शन्न उरूजी भवतु स्वदाभिः शम्रोदसी बृहदी शन्नो अद्रिशन्नो देवानां सुखवानि सन्तु शन्नो अग्निर्ज्योतिरनीको अस्तु शन्नो मित्रावरुणावश्विनाशं शन्नः सुहृदां सुहृदानि सन्तु शन्न इशिरो अभिवादुवाद शन्नोऽध्यावा पृथिवी पूर्वहुदौ शमन्तरिक्षं दृशये नो अस्तु शन्न ओषधिर्वनिनो भवन्तु शन्नो रजसस्पतिरस्तु जिष्णुः शन्न इन्द्रो वसुभिर्देवो अस्तु श्यामादित्येभिर्वरुणस्तु शंसः शन्नो रुद्रो रुद्रेभिर्जलाश शन्नस्तुष्टाग्नाभिरिह शृणोतु शन्नः सोमो भवतु ब्रह्मः शन्नः शन्नो घ्रावाणशमुसन्तु यज्ञ शन्नः स्वरूणां विदयो भवन्तु शम्नः प्रस्व शम्मस्तु वेदीः शन्नः सूर्या उरुचक्षा उदेतु शन्नश्चतस्रप्रदिशो भवन्तु शन्नः पर्वता ध्रुवयो भवन्तु शन्नः सिन्धवशमुसन्द्वावः शन्नो अदितिर्भवतु व्रतेऽपि शन्नो भवन्तु मरुदस्वर्गाः शन्नो विष्णुशमुपूषानो अस्तु शन्नो भवित्रं शम्मस्तु वायुः शन्नो देवा सविता त्रायमाण शन्नो भवन्तु उषसो विभाति शन्नः पर्जन्यो भवतु प्रजाभ्यः शन्नक्षत्रस्य पतिरस्तु शम्भु शन्नो देवा विश्वदेवा भवन्तु शं सरस्वती सखदीभिरस्तु शमभिषाज शम्मुरादिषाज शन्नो दिव्याः पार्थिवा शन्नो अभ्या शन्नः सत्यस्य पदयो भवन्तु शन्नो अर्वन्दशमुसन्तु गाव शन्नर्भव सुहृदसुहस्त शन्नो भवन्तु पितरो हवेषु शन्नो अज एकपाद्देवो अस्तु शन्नो हिर्बुध्न्य शं समुद्र शन्नो अपान्नपाल्पिरुरस्तु शन्नः कृष्णिर्भवतु देवगोपा आदित्या रुद्रापसवो जूषन्देधं ब्रह्म क्रियमाणं नवीयः शृण्वन्तु नो दिव्या पार्थिवासो गोजाता उदये यज्ञियास ये देवानां यज्ञियानां मनोरजत्रा मृदार्दज्ञाः तेनो रासन्तामुरुगायाम् अद्य यूयं पादः स्वस्तिभिः सदा न